परमात्मे नमः। श्रीमद्भगवद्गीता अथ पञ्चदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधःशाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि अस्य पर्णानि यस्मौ वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रबालाः अधश्च मूला न्यनुसन्ततानि कर्मानुबन्धेनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न च दीर्णत संप्रतिष्ठा अश्वत्थमेनं सुविरोढमूलम् अशङ्गशस्त्रेण दृढेण चित्वा ततः पदन्तत् परिमार्गितव्यै यस्मिन् गता न निवर्तन्त भूयः तमेव चाद्यं पुरुषों प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्माणमोह जितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुख दुख सज्ञैर् गच्छन्त्य मूढाः पदमव्ययन्त न तद्भासयते सोऽयो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धमा परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरै यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः ब्रूहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रै चक्षुस्पर्शनं च रसनघ्राणमेव च अधिष्ठाय मनश्चायौ विषयानुपसेवते उत्क्रामन्तं स्थितं वापि वुञ्चनौ वा गुणानुवृतं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितम् यतन्तो प्रकृतात्मानो नैनं पश्यन्त चेतसः यदादित्यगतन्तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो बिद्धिमामकं गामाविश्य च भूतानि धारयाम्याहमोजस पुष्णामि चौषधीः सर्वा सोमो भूत्वा रसात्मकः अहौ वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणाप्राणसमायुक्तः पचाम्यन्यै चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिर्ज्ञानमपोहनैश्च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहम् द्वाविमौ पुरुषौ लोके षडश्चाक्षर एव च षडः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्मन्नः प्रणिमात्मेतुधारितः यो लोकत्रयमाविश्य विवर्त्य व्ययैश्वरः यस्माच्छरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च कथितः पुरुषोत्तमः यो मामेवं सम्मूढो जानति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतत् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्स इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाय योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु।